अष्टाक्षर श्रीराममन्त्रस्तोत्रम्। स सर्वं सिद्धिमासाद्य ह्यन्ते रामपदं व्रजेत्। चिन्तयेच्चेतसा नित्यं श्रीरामशरणं मम। विश्वस्य चात्मनो नित्यं पारतन्त्र्यं विचिन्त्य च। चिन्तयेच्चेतसा नित्यं श्रीरामशरणं मम। अचिन्त्योऽपि शरीरार्धे स्वातन्त्र्येणैव विद्यते। चिन्तयेच्चेतसा नित्यं श्रीरामशरणं मम। आत्माधारं स्वतन्त्रं च सर्वशक्तिं विचिन्त्य च। चिन्तयेच्चेतसा नित्यं श्रीरामशरणं मम। नित्यात्मगुणसंयुक्तो नित्यात्मतनुमण्डितः। नित्यात्मकेलिनिरतः श्रीरामशरणं मम। गुणलीलास्वरूपैश्च मितिर्यस्य न विद्यते। अतो वाङ्मनसा वेद्यः श्रीरामशरणं मम। कर्ता सर्वस्य जगतो भर्ता सर्वस्य सर्वगः। आहर्ता कार्यजातस्य श्रीरामशरणं मम। वासुदेवादिमूर्तीनां चतुर्णां कारणं परं। चतुर्विंशतिमूर्तीनां श्रीरामशरणं मम। नित्यमुक्तजनैर्जुष्टो निविष्टः परमे पदे। पदं परमभक्तानां श्रीरामशरणं मम। महदादिस्वरूपेण संस्थितः प्राकृते पदे। ब्रह्मादिदेवरूपैश्च श्रीरामशरणं मम। मन्वादीनृपरूपेण श्रुतिमार्गं बिभर्ति यः। यः प्राकृतस्वरूपेण श्रीरामशरणं मम। ऋषिरूपेण यो देवः वन्यवृत्तिमपालयत्। योऽन्तरात्मा च सर्वेषां श्रीरामशरणं मम। योऽसौ सर्वतनुः सर्वनामा सनातनः। आस्थितः सर्वभावेषु श्रीरामशरणं मम। बहिर्मत्स्यादिरूपेण सद्धर्ममनुपालयन्। परिपाति जनान् दीनान् श्रीरामशरणं मम। यश्चात्मानं पृथक् कृत्य भावेन पुरुषोत्तमः। अर्चायामास्थितो देवः श्रीरामशरणं मम। अर्चावताररूपेण दर्शनस्पर्शनादिभिः। दीनानुद्धरते योऽसौ श्रीरामशरणं मम। कौशल्याशुक्तिसञ्जातो जानकीकण्ठभूषणः। मुक्ताफलसमो योऽसौ श्रीरामशरणं मम। विश्वामित्रमखत्राता ताटकागतिदायकः। अहल्याशापशमनः श्रीरामशरणं मम। पिनाकबञ्छनः श्रीमान् जानकी प्रेमपालकः। जामदग्न्यप्रतापघ्नः श्रीरामशरणं मम। राज्याभिषेकसंहृष्टः कैकेयी वचनात् पुनः। पितृदत्तवनक्रीडः श्रीरामशरणं मम। जटाचीरधरो धन्वी जानकी लक्ष्मणान्वितः। चित्रकूटकृतावासः श्रीरामशरणं मम। महापञ्चवटीलीला सञ्जाता परमोत्सवः। दण्डकारण्यसञ्चारी श्रीरामः शरणं मम। खरदूषणविच्छेदी दुष्टराक्षसभञ्जनः हृतशूर्पणखाशोभः श्रीरामः शरणं मम। मायामृगविभेक्ता च हृतसीतानुतापकृत् जानकी विरहाक्रोशी श्रीरामः शरणं मम। लक्ष्मणानुचरो धन्वी लोकयात्रा विडम्बकृत् पम्पातीरकृतान्वेषः श्रीरामः शरणं मम। जटायुगतिदाता च कबन्धगतिदायकः हनुमत्कृतसाहित्य श्रीरामः शरणं मम। सुग्रीवराज्यदश्रीशो वालीनिग्रहकारकः अङ्गदाश्वासनकरः श्रीरामः शरणं मम। सीतान्वेषणनिर्मुक्त हनुमत्प्रमुखव्रजः मुद्रानिवेशितबलः श्रीरामः शरणं मम। हेलोत्तरितपाथोधिर्बलनिर्धूतराक्षसः लङ्कादाहकरो धीरः श्रीरामः शरणं मम। रोषसम्बद्धपातोधिर्लङ्काप्रासादरोधकः रावणादिप्रभेता च श्रीरामः शरणं मम। जानकी जीवनत्राता विभीषणसमृद्धितः पुष्पकारोहनासक्तः श्रीरामः शरणं मम। राज्यसिंहासनारूढः कौशल्यानन्दवर्धनः नामानिर्धूतनिरयः श्रीरामः शरणं मम। यज्ञकर्ता यज्ञभोक्ता यज्ञभर्ता महेश्वरः अयोध्यामुक्तिधः शास्ता श्रीरामः शरणं मम। प्रपठेद्यः शुभं स्तोत्रं मुच्येत भवबन्धनात् मन्त्रश्चाष्टाक्षरो देवः श्रीरामः शरणं मम। प्रपन्नः सर्वधर्मेभ्यो मामेकं शरणं गतः पठेन्निदं मम स्तोत्रं मुच्यते भवबन्धनात्। इति बृहद्ब्रह्मसंहितान्तर्गत अष्टाक्षरश्रीराममन्त्रस्तोत्रम्।